गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वराय गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजेभ्यो नमः। श्रीमते रामानुजाय नमः। ఓం నమో వెంకటేశాయ. తూంగుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు కూడా వేద పట్టణంలో భాగంగా ఈరోజు ఓం సృష్టివాం యజ్ఞ ఉద్యతః సజోషామనుష్వద్వృక్తబర్హిషో యజద్వై आय इन्द्रावरुणाविशे आज्यमहे सुम्नाय मह अववर्तत ताहि श्रेष्ठा देवता तुजा शूराणां सविष्ठा ताहि भूतम्। मघोनां महिष्ठा तु विशुस्मरुतेन वृत्रतुरा सर्वसेना त्रागृणीः नमस्येभिः शूषैः सुम्नेभिरिन्द्रावरुणाचकानाः वज्रेणान्यः शवसा हन्ति वृत्रं सीशक्यन्यो वृजनेषु विप्रः ज्ञाच्य यन्नरच्य वा वृदन्त विश्वे देवासो नरां स्वगूर्ताः प्रैभ्य इन्द्रावरुणामहित्वा ज्योत्स्य पृथिवीभूतमर्मुर्वीः सगित्सुधानुहुस्ववारुदावेन्द्रायो वां वरुणदाशतित्मन् ईशासद्विषस्तरेदास्वान्नं सद्रयिं रैवतस्य जनान्। ॐ शान्तिः शान्तिः शान्तिः।